Bye. जयो जानं यत्तं मतं मम तत्क्षेत्रं यज्जयादृष्ट यद्विकार्यतश्च तर्च्या यत् स जयो यत्प्रभावश्च तत्समासेन मे शृणु दृष्टिभिर्बहुधा गीतं चन्द्रोभिर्विधै ब्रह्मसूत्रपदैश्चैव <Sess> हेतुमद्भिर्विनिश्चितैः महाभूतान्यहङ्कारः बुद्धिरव्यक्तमेव च पञ्च विश्वङ्गः वोत्तरादरण्भाधिषु नित्यं जनमचित्तत्वं हिशकानि तोपपत्तिषु मह्यानन्ययोगेना भक्तिरव्यभिचारिणी विविधदेशसेविकम् अदतिविज्ञसंमसदि अध्ययनवर्धनं ज्ञानाद् दर्शनम् एतद् ज्ञानमिति रोगम् अज्ञानं केतौ व्यथा नेयं यत् च तवक्षामि यज्ञवावः मष्टुते अनादिवत्परं ब्रह्मा न सत्तन्ना च दुःख्यते सर्वदं पाणिपादं तद सर्वतोखिलं लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियगुणाभासं सर्वेन्द्रियविवर्जितम् अशक्तं सर्वभृश्चैवुणं गुणभोक्तृच बहिरन्तश्च भूतानां चरं चरमेव च सूक्ष्मत्वातरविध्येयम्

नोपलिके सर्वत्रावस्थितो Thank <laughs>